गौरी शिववायुवराय आञ्जनीकेसरीसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलं वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्राप्रभूताय आञ्जनेयाय मङ्गलं पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम् सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम् दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम् करुणारसपूर्णाय फलापूपप्रियाय च माणि क्यहारकण्ठाय आञ्जनेयाय मङ्गलम् भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम् गन्धमादनवासिने आञ्जनेयाय मङ्गलम् पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम् केसरीपुत्रदिव्याय सीतान्वेषपराय च वानराणां वरिष्ठाय आञ्जनेयाय मङ्गलम् इति श्री आञ्जनेयमङ्गलाष्टकम्